लंबोदरं परं सुंदर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रं ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लंबोदरं परं सुंदर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रं ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लंबोदरं परं सुंदर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रं ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लंबोदरं परं सुंदर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रं ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लंबोदरं परं सुंदर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रं ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लंबोदरं परं सुंदर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रं ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लंबोदरं परं सुंदर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रं ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लंबोदरं परं सुंदर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रं ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लंबोदरं परं सुंदर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रं ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लंबोदरं परं सुंदर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रं ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लंबोदरं परं सुंदर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रं ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लंबोदरं परं सुंदर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रं ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लंबोदरं परं सुंदर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रं ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लंबोदरं परं सुंदर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रं ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लंबोदरं परं सुंदर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रं ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि।
लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि।
लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि।
लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि।
लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं त्रिनयनं परं पवित्रम् ऊर्ध्वदिवाकरनिभोज्ज्वल कान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। लम्बोदरं परं सुन्दर एकदन्तं पीताम्बरं